सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। द्वादशस्य दशकस्य द्वितीयः श्लोकः। कष्टं प्रजाः सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूरम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत्। पदच्छेदः। कष्टं प्रजाः सृजति मयि अवनिः निमग्ना स्थानं सरोजभव कल्पय तत् प्रजानाम् इति एवं एषः कथितः मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत्। अन्वयः। मनुना हे सरोज भव मयि प्रजाः सृजति सति अवनिः निमग्ना कष्टं तत्प्रजानां स्थानं कल्पय इति एवं कथितः एषः स्वयंभूः हे अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत्। अथ मनुविलापं वर्णयति। स्वयंभुवमनुः तस्य व्यसनम् आह। मनुना कथितः स्वयंभूः तव पादयुगं व्यचिन्तीत्। मनुना स्वयंभुवमनुना कथितः मनोः कथनं मनोः विलापः अस्ति। हे सरोज भव मयि प्रजाः सृजति सति अवनिः निमग्ना कष्टं तत् प्रजानां स्थानं कल्पय इति। हे सरोज भव हे ब्रह्मन् हे ब्रह्मदेव मयि प्रजाः सृजति सति मनौ मयि प्रजाः जनान् सृजति सति सृष्टवति सति यदा अहं प्रजाः सृजन्नासं तदा प्रजासृष्टिसमये अवनिः भूमिः निमग्ना जले नितरां मग्ना अंभसि निमग्ना भवति कष्टं दुःखावहं भवति। प्रजानां वासार्थं स्थानम् अपेक्षितं ननु इदानीम् अनाश्रयत्वात् अहं भवन्निर्देशं सृष्टिकर्म कर्तुम् असमर्थः तस्मात् प्रजानां स्थानं मया सृष्टानां प्रजानां स्थानम् आवासस्थानं कल्पय विधेहि वासस्थलं देहि इत्येवम् इति एवम् अनेन प्रकारेण मनुना कथितः मनुना प्रार्थितः मनुना विज्ञापितः एषः स्वयंभूः ब्रह्मा एषः स्वयंभूः ब्रह्मा एषः भगवतः विष्णोः नाभिकमले जातः स्वयंभूः ब्रह्मा। हे अम्भोरुहाक्ष कविः संबोधयति। हे पंकजाक्ष हे कमललोचन हे विष्णो स्वयंभूः तव पादयुगं भगवतः विष्णोः श्रीनारायणस्य पादयुगं पादयोः युगं चरणारविन्दद्वन्द्वं व्यचिन्तीत् ध्यातवान् चिन्तयामास भगवच्चरणं भगवत्पादयुगं चिन्तितवान्। व्यचिन्तीत् इत्यत्र विपूर्वकात् चिति स्मृत्याम् इत्यस्मात् लुङ्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम्। भागवते तृतीये स्कन्धे त्रयोदशे अध्याये श्लोकोऽस्ति। मनुरुवाच आदेशेऽहं भगवतो वर्तयामीव सूदन स्थानं त्विहानुजानीहि प्रजाना मम च प्रभो हे प्रभो हे समर्थ अमीव सूदन हे पापनाशन भगवतः आदेशे भगवतः आज्ञायाम् अहं वर्तये भगवतः आज्ञाम् अहं पालयामि इह प्रजानां मम च स्थानम् अनुजानीहि अत्र प्रजानां मम च स्थानं वासस्थानम् अनुजानीहि देहि। अग्रे श्लोकः यदोकः सर्वसत्त्वानां महीमग्ना महाम्भसि अस्या उद्धरणे यत्नो देव देव्या विधीयताम्
सर्वसत्त्वानां सर्वप्राणिनाम् ओकः वासस्थानं यत् मही भूमिः महाम्भसि जले मग्ना अस्याः देव्याः भूमिदेव्याः उद्धरणे उन्नमने हे देव यत्नः विधीयताम्। अग्रे श्लोकः परमेष्ठी तु अपां मध्ये तथा सन्नाम अवेक्ष्य गां कथमेनां समुन्येष्ये इति दध्यौ धिया चिरम्। परमेष्ठी तु ब्रह्मदेवः अपां मध्ये जलमध्ये तथा सन्नां गां तथा तेन प्रकारेण मग्नां भूमिम् अवेक्ष्य दृष्ट्वा एनां कथं समुन्येष्ये इति धिया बुद्ध्या चिरं दध्यौ किञ्चित् चिन्तितवान्। नारायणीय श्लोकसारः हे सरोज भव मयि प्रजाः सृजति सति भूमिः जले नितरां मग्ना भवति कष्टम् अतः मया सृष्टानां तासां प्रजानां निवासार्थं स्थानं विधेहि इत्येवं मनुना प्रार्थितः ब्रह्मदेवः भगवतः विष्णोः पादयुगलमेव ध्यातवान्। कष्टं प्रजाः सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूरम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।